श्रीमद्भगवद्गीते चतुर्थोऽध्यायः 22 श्लोकम्। एदृच्छलाभः सन्तुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते कदशङ्कस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्मकविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मसमाधिना दैवमेवापरे यज्ञं योगेन पर्युभाषते ब्रह्माग्नावपरे यज्ञं यज्ञेनैवोपजुक्पति श्रोत्रादीनिन्द्रियान् यन्ये संयमाग्निषु जुक्पति शब्दादीन् विषयानन्य इन्द्रियाग्निषु जुक्पति सर्वाणि इन्द्रियकर्माणि प्राणकर्माणि चापरे संयमयेराग्नौ जुक्पति ज्ञानदीपिते द्रव्ययज्ञास्तपो यज्ञा योगयज्ञास्तथा स्वाध्यायज्ञा च यदय संसिदव्रताः अपाने जुग्वति प्राणं प्राणे अपानं तथा परे प्राणाभानकतिरुद्वा प्राणायामपरायणाः अपरे नियदाहारा प्राणन् प्राणेषु जुग्वति सर्वेभ्येते यज्ञविदो यज्ञक्षपिदकल्मषाः यज्ञचिष्टामृतभुजो यान्ति ब्रह्म सनातनं नायं लोकोऽस्त्य यज्ञस्य कुतोऽन्यगुरुषत्तम एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान् विद्धितान् सर्वान् एवं ज्ञात्वा विमोक्षसे श्रेयान् द्रव्यमयात् यज्ञात् ज्ञानयज्ञ परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानेनस्तत्त्वदर्शिनः ज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतानि चेशेन द्रक्ष्यस्यात्मा आत्मन्यतो मयि अपि चेदसि भावेभ्य सर्वेभ्य भावकृत्तमः सर्वं ज्ञानप्लवेनैव विर्जिनं सन्दरिष्यसि यदैतांसि समिद्धोऽग्नेर् भस्मसात् कुरुतेऽर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तदा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्पर संयदेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरो नाधिगच्छति अज्ञश्च श्रद्धानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसंन्यस्य कर्माणं ज्ञानसञ्छिन्न संशयम् आत्मबन्धं न कर्माणि निबध्नन्ति धनञ्जय तस्मादज्ञानसम्पोदं कृत्स्नं ज्ञानाशिनात्मनः चित्वैनं संशयं योगम् आदिष्टोदिष्ट भारत ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।